वायोः पूर्वम् अत्र वृक्षाः सन्ति। वृक्षं पुरतः स्थापयति। एषः वृक्षः एषः पर्वतः। एषः वृक्षः भवान् भवतः पुरतः स्थापयति। एषः वृक्षः एषः पर्वतः। पश्यतु भूमिः गुरुः इत्युक्ते भूमौ उत्पन्नः वृक्षः अपि गुरुः। कुतः? सर्वदा स्थिरः भवति। तत्र जीवनं सर्वं परार्थं करोति। वृक्षस्य जीवनं परार्थं। पश्यतु वृक्षस्य काण्डं, वृक्षस्य शाखाः, एतद् वृक्षमेव स्थापयन्ति। सर्वदा परार्थः। तस्य मूलं, तस्य काण्डं, तस्य शाखा, तस्य पत्राणि, तस्य पुष्पाणि तत्र स्थापयति। तस्य फलानि तदपि स्थापयति। एतत् फलानि पुष्पाणि स्वीकरोतु। तस्य पुष्पाणि उपरि स्थापयति। तस्य पुष्पाणि, तस्य फलानि सर्वाणि परार्थानि। अधः स्थापयति। चिन्ता नास्ति। कदलीफलम् अधः एव भवति। एवं स्थापयति। एकैकं दर्शनं भवती एव प्रतिबन्धकत्वेन तिष्ठति। दर्शनीयं खलु? इदानीं पश्यतु। एतस्य वृक्षस्य मूलं वृक्षः स्वीकरोति वा? वृक्षस्य मूलेन औषधं स्वीकरोति वा? वृक्षस्य वृक्षस्य एतत् मूलं स्वीकरोति वा? काण्डं खादति वा? शाखां खादति वा? स्वपत्राणि खादति वा? स्वपुष्पाणि धारयति वा? स्वफलानि स्वयं खादति वा? सर्वमपि परार्थमेव। मूलं भवान् वदतु। सत्यं गुरुनाथ। एषः वृक्षः किमपि परार्थं सर्वं परार्थं करोति। मूलमपि औषधरूपेण, काण्डं किं रूपेण? दारुरूपेण। वृक्षदारुरूपेण। शाखाः
शाखाः द्वाररूपेण द्वाररूपेण कवाटरूपेण कवाटरूपेण वातायनरूपेण वातायनरूपेण उपयुज्यन्ते। उपयुज्यन्ते। जीवनसमयेऽपि वृक्षः परोपकारं करोति। मरणानन्तरमपि वृक्षः परोपकारं करोति। परोपकारजीवनः खलु उपनिषत्। आम यदुराजा ज्ञातं वा भूमिः इत्युक्ते अत्र आगच्छ अत्र आगच्छ अत्र आगच्छ। भूमिः इत्युक्ते पर्वतः अपि भूमिरेव। एषः पर्वतः सर्वदा वृक्षवत् परोपकारकरः। पर्वतद्वारा मेघाः आकृष्टाः भवन्ति। मेघानां द्वारा वर्षं भवति। पर्वतद्वारा बाबू अत्र भाषणं अत्र क्रीडा मास्तु। ते क्रीडा मास्तु। क्रीडा मास्तु। उत्तिष्ठतु। उपविशन्तु। केवलं परस्परं दूरे दूरे उपविशन्तु, समीपे न। एकैकः ज्येष्ठः एकैकं बालकं स्वसमीपे स्थापयति। यदा अहं वदामि तदा भवान् कुत्रचित् तस्य समीपे गच्छति, उपविशति। भवान् स्वीकरोतु विद्यानाथः एतं बालकं। वत्स विद्यानाथसमीपे तिष्ठतु। उत्तिष्ठतु, तत्र गच्छतु। विद्यानाथ अत्र भवतः अङ्के उपविश। अङ्के भवान् अङ्के उपविशतु। भवतः अङ्के एषः भवति। भवतः अङ्के अस्ति सः। भवतः अङ्के भवत्पुत्रः भवति। एवं पर्वतः अस्माकं वर्षप्रेरकः, जरीप्रेरकः, नदीप्रेरकः, बहु तापं प्राप्नोति। शीतलजलझरीं प्रसारयति इति एषः पर्वतस्य उपदेशः। ज्ञातं वा? ज्ञातं गुरुनाथ। सम्यक् ज्ञातं गुरुनाथ। यद् वदामि तद्गुणं दर्शयति। वायुः द्विविधः अस्ति। एकः वायुः प्राणवायुः। एकः वायुः बहिः वृक्षादिकम्पनहेतुः। वायुद्वारा एव वृक्षाः कम्पन्ते इति एकः वायुः। प्राणः सर्वप्राणिनां शरीरे तिष्ठति। त्वं प्राणी स्वपितु वदतु। स्वपितु
भवान् जीवन् अस्ति वा न जीवन् अस्ति वा? भवान् जीवन् अस्ति वा न जीवन् अस्ति वा? वायुः गच्छति। यदा वायुर्गच्छति सः प्राणी जीवति। त्वमपि तथैव। यदि वायुः नास्ति तदा प्राणी निर्जीवः भवति। वायोः बहुतृप्तिः। किञ्चिदाहारेण एकः प्राणी जीवति। महाहारेणापि एकः प्राणी जीवति। अल्पाहारः महाहारः इति भेदः नास्ति। ओ सत्यम्। अतः भवान् वायुं गुरुं चिन्तितवान् वा? कथं गुरुं चिन्तितवान्? वायुरेव वदति। भवान् वदतु किमर्थं वायुर्गुरुः? किमर्थं वायुर्गुरुः इति वदतु। गुरुः एतत् सारांशरूपेण वदतु। वायुः सर्वान् जीवयति। सर्वेषु प्राणरूपेण तिष्ठन्ति। अतः वायुस्पर्शेनैव वृक्षाणि वीक्षन्ति, हर्षमपि भवति। यदि वायुः नास्ति चेत् वयं न जीवामः। ज्ञातं वा यदुमहाराज गजः शरीराः किन्तु प्राणः समानः एव। लघुशेषे शशः इत्युक्ते कुन्देलु। कुन्देलु अन्तः लघुप्राणः इति भेदः नास्ति। अतः वायुः अल्पशरीरेपि जीवति महाशरीरेपि जीवति। अहं वायुद्वारा शरीरं महद्भवतु शरीरम् अल्पं भवतु इति न चिन्तयामि। अल्पं वा भवतु शरीरं महद्वा भवतु शरीरं यत्र क्वापि जीवेयम् अहम् इति वायुद्वारा शिक्षितवान्। ओ तथा वा? तर्हि वयं गृहं बृहद् भवेदिति गृहं लघु अस्ति इति बाधां न कुर्मो वा? आम्। तर्हि अन्यः विषयः वायोः अस्ति वा इति भवतः सन्देहः अस्ति खलु? वदामि शृणोतु। वायोः सुगन्धः दुर्गन्धः इति भेदो नास्ति।
नास्ति सुगन्धमपि स्वीकरोति सुगन्धमपि स्वीकरोति दुर्गन्धमपि स्वीकरोति दुर्गन्धमपि स्वीकरोति असह्यं गन्धं स्वीकरोति असह्यं गन्धं स्वीकरोति सुगन्धमपि स्वीकरोति सुगन्धमपि स्वीकरोति सुगन्धे इच्छां न करोति सुगन्धे इच्छां न करोति दुर्गन्धे द्वेषं न करोति दुर्गन्धे द्वेषं न करोति दुर्गन्धमपि त्यजति दुर्गन्धमपि त्यजति सुगन्धमपि त्यजति सुगन्धमपि त्यजति पश्यतु पश्यतु वायोः कथं समानता समानता आम् ज्ञातं मुने अतीव सन्तोषः इदानीं तर्हि अन्यः गुरुः कः एतं वायुं गौरवेण प्रेषयामः इदानीं आकाशं गुरुं उपरि आह्वयामः पूर्वं शून्यमासीत् शून्यमेव एक रूपं धारयित्वा अत्र स्थापयामः शून्यमेव एकं रूपं स्थापयित्वा अत्र स्थापयामः एतद् आकाशमेव इदानीं रूपं स्वीकरोति उपविश आकाश एषः आकाशः मम एकः गुरुः कथं गुरुः वदामि सः अन्तः तिष्ठति बहिः तिष्ठति अन्तः तिष्ठति बहिः तिष्ठति इतः तत्र न गच्छति ततः अत्र न गच्छति पश्यतु तत्पात्रं पार्श्वस्थ तदपि तत्र पार्श्वस्थ भवान् पुरतः आगच्छतु अत्र पर्याप्तं पश्यतु आकाशम् अन्तः अस्ति तस्य उत्तरीयं धारयतु अन्तर्गत्वा तत्रैव पश्यतु आकाशः बहिरपि अस्ति इदानीं भवान् एवं आलिङ्गतु पश्यतु आकाशः मम अन्तरस्ति पश्यतु इदानीं महोदय आवरणं करोतु पश्यतु आकाशं मम बहिरस्ति इदानीं पश्यतु यदु महाराज आकाशः अन्तर्बहिर्व्यापृतः कुत्रापि न गच्छति किन्तु आकाशं विना किमपि कार्यं न भवति खादति वा भवान् फलं ददामि फलस्य किञ्चित् त्वचं ददामि
त्वचं स्वीकरोतु त्वचं स्वीकरोतु त्वचं स्वीकरोतु त्वचं स्वीकरोतु प्रथममेवं करोतु त्वचं स्वीकरोतु खादतु तिष्ठतु खादनसमये अन्तः आकाशः भवेद्वा न वा यदि अन्तः खाली नास्ति कथं खादति वदतु आम् सत्यं खादनार्थं खादतु खादनार्थं मम अन्तः खाली अपेक्षिता इत्युक्ते आकाशमेव भोजयति किन्तु आकाशः आत्मनः प्रकटनं न करोति ज्ञातं खलु एवमेव बहिः अस्ति कुत्र अस्ति यत्र खाली अस्ति तत्र अस्ति यदि खाली नास्ति कुत्र तिष्ठति सत्यं वा न वा अहमस्मि खाली अस्ति अस्मि खाली अस्ति अहमस्मि अहमस्मि चेत् खाली अस्ति खाली अस्ति चेदहमस्मि अहमस्मि चेत् खाली अस्ति खाली अहं खाली अहं खाली अहं खाली अहं ज्ञातं वा नाम नास्ति आकाशस्य रूपं नास्ति आकाशस्य नाम नास्ति आकाशस्य रूपं नास्ति आकाशस्य प्रकटनबुद्धिर्नास्ति आकाशस्य प्रकटनबुद्धिर्नास्ति आकाशस्य एतावता भवतः भूमिः एका गुरुः वायुः एकः गुरुः आकाशः एकः गुरुः आकाशः निराडम्बरता विषये गुरुः गुरुः आकाशः निराडम्बरः सर्वकार्याणि करोति गृहनिर्माणस्य आकाशं गृहनिर्माणस्य आकाशं कूपनिर्माणस्य आकाशं कूपनिर्माणस्य आकाशं पाकनिर्माणार्थमाकाशं पाकनिर्माणार्थमाकाशं भोजनार्थम् आकाशं क्रीडार्थमाकाशं
परपीडार्थं चाकाशं परपीडार्थं चाकाशं परपीडार्थं चाकाशं परपीडार्थं चाकाशं सर्वत्राकाशं वर्तते सर्वत्राकाशं वर्तते इति आकाशं नमामः। आकाशं सादरं प्रेषयामः। आकाशं पृथिवी वायुराकाशं आपः मानतः आगच्छ मातः आगच्छ अम्बा पिपासा भवति गंगामाता आगच्छ गोदावरी मातरागच्छ गंगा मातरागच्छ यमुना मातरागच्छ सरयू मातरागच्छ जलाशागच्छ आगच्छ आगच्छ जलमातस्त्वम् आगच्छ पश्यतु वृद्धा गंगा माता कष्टं नैव न चिन्तयत्येषा कष्टं नैव चिन्तयत्येषा पुत्राः यत्र जलमिच्छन्ति गंगा माता तत्र गच्छति गंगा मातरं नमामः गंगा मातरं नमामः हस्तप्रक्षालनं कुर्मः गंगा मातरमुपयुज्य हस्तप्रक्षालनं कुर्मः प्राणं तत्रैव कुर्मः जलं गृहीत्वा गच्छामः जलं गृहीत्वा गच्छामः जलं गृहीत्वा गच्छामः जलं गृहीत्वा गच्छामः स्नानं कुर्मः दानं कुर्मः गंगातीरे दानं कुर्मः गंगातीरे होमं कुर्मः गंगातीरे स्नानं कुर्मः गंगातीरे विश्वनाथः गंगातीरे विश्वनाथः गंगातीरे रामचंद्रः गंगातीरे विश्वनाथः गंगातीरे रामचंद्रः गंगातीरे त्र्यंबकेश्वरः गंगातीरे चंद्रकेश्वरः मानसदेवी गंगातीरे बदरीनारायणः अलकनंदा गंगातीरे केदारेश्वरस्येवः केदारेश्वरदेवः का
मंदाकिनी गंगा तीरे मंदाकिनी गंगा तीरे मंदाकिनी गंगा तीरे मंदाकिनी गंगा तीरे राजमहेंद्री गंगा तीरे राजमहेंद्री गंगा तीरे राजमहेंद्री गंगा तीरे राजमहेंद्री गंगा तीरे त्र्यंबकेश्वर गंगा तीरे त्र्यंबकेश्वर गंगा तीरे अस्माकं सर्वेऽपि ग्रामाः अस्माकं सर्वे विद्याः गंगा तीरे तटाकतीरे सरोवर तीरे जलमस्ति चेदस्माकं फलमस्ति अस्माकं फलं जलं सर्वं बलं गंगायाः जीवनतः या का वा सा वा नदी सर्वा नदी गंगा एव आकाशतः Amen. 5:45. Idea nothing. सर्वत्र एवं जलम न यदु महाराजा पश्यतु गंगा माता कथम अनुगृह्णाति गंगा माता कथम बहु उत्तमा गंगा वयः न गणयति जीवनं ददाति जीवनं विना कथम जलस्य नाम जीवनं जीवनं मधुरं जलं सर्वदा मधुरं वयं कलुषितं कुर्मः अतः वयं एवं रीत्या बहून् विषयान् चिन्तयितुं शक्नुमः एतां जलरूपां मन्दं प्रेषयामः अम्ब नमस्ते अम्ब नमस्ते धन्यवादस्ते धन्यवादस्ते स्थाप्य देवानाम् आहुतिर्दद्मः अग्निं प्रतिष्ठाप्य गृहे पाकं कुर्मः अग्निं प्रतिष्ठाप्य घटान् कुर्मः किं न कुर्मः रात्रौ अग्निरेव दीपः विद्युदपि अग्निरेव सूर्यः अग्निरेव चन्द्रः अग्निरेव कान्तिः अग्निरेव किरणः अग्निरेव किं न भवति बहु भवति अतः वयं अग्निं पूजयामः अग्निसमीपे अधियामहे अग्निसमीपे अधियामहे भर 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 भर
जठरेऽप्यस्ति अग्निः जठरेऽप्यस्ति अग्निः अग्निर्नास्ति चेन्मृत्युः प्राणः नास्ति चेन्मृत्युः अग्निर्नास्ति चेन्मृत्युः अग्निर्नास्ति चेन्मृत्युः चिटपट चिटपट अग्निः चिटपट चिटपट अग्निः अग्निर्नास्ति चेन्मृत्युः सर्वप्राणितार्थम् अग्निः सर्वान् रक्षति अग्ने गुरो नमस्ते भवतीं श्रद्धया वयं वदतु भवतीं श्रद्धया मंत्रपूर्वकम् आह्वयामः मंत्रपूर्वकम् विसृजामः कृपया चलतु चलतु कष्टं कल्पितः अग्ने नमस्कारं करोतु नमस्कारम् अग्ने नमस्ते अग्ने नमस्ते अग्ने नमस्ते अग्निमीळे पुरोहितं यज्ञस्य देवमृत्युजं होतारं रत्नधातमम् अग्निः पूर्वेभिऋषिभिरीड्य नूतनैरुता तदेवाएह वक्षति। अद्य दीपोत्सवः वर्तते। अग्निः इदानीं ज्वलितः। इतोपि 24 गुरवः अस्माभिरुक्ताः। वदतु 24 गुरवः मम सन्ति। इदानीं 6 गुरवः निरूपिताः। गुरु सर्वं प्रपञ्चं गुरुरिति भावयामः। इदानीं गंगातीरे दीपज्वलनार्थं प्रत्यक्षाग्निपूजां कुर्मः। यदुमहाराज मया सह आगच्छ। श्वः प्रातरेव पुनः अग्निपूजया कार्यक्रमम् आरभामहे। ओ तथा वा? तर्हि कस्मिन् समये श्वः? श्वः सर्वैरपि 7 एव आगन्तव्यम्। अत्रैव होमः भवति। अनन्तरं भगवान् उद्धवं प्रति यमुपदेशं कृतवान्। श्रीशुकः परीक्षिन् महाराजं प्रति यं ब्रह्मोपदेशं कृतवान्। तमुपदेशं वयमपि शृणुमः। अस्तु वा? अस्तु। अतः भवन्तः सर्वेपि इदानीं दीपोत्सवार्थं सर्वेपि सज्जाः भूत्वा गच्छन्तु। सर्वेपि अत्र आगच्छन्तु। दीपं वर्तिकां सर्वां गृहीत्वा आगच्छन्तु। रात्रौ पुनः 7 अथवा अर्धरात्रौ न कर्तव्यम्। अतः सन्ध्यासमये इति अत्र प्रसङ्गं वयं समापयामः। श्वः प्रातः पुनः 7 एव अग्निपूजा भविष्यति। तदनन्तरं
सार्धाष्टवादनपर्यन्तम् अग्निपूजा होमः भवति। भागवत सप्ताह समाप्ति होमः भवति। श्वः प्रत्येक होमः, तत्र विष्णुसहस्रनाम होमः भवति। अतः भवन्तः सर्वेपि प्रातरेव 7 स्नानं कृत्वा श्रद्धया आगच्छन्तु। तदनन्तरं वयं 8:30 समये वयं कृष्णलीलोत्सवं कुर्वन्तः काशीं बृन्दावनं कुर्मः। काशीनगरीं सर्वां बृन्दावनं कुर्मः। कृष्णस्वरूपाः, गोपिकास्वरूपाः, बालिकास्वरूपाः, युवानः न सन्ति, वृद्धाः न सन्ति, सर्वेपि लघुबालकाः गत्वा असीतीरे स्नानं कुर्मः। यदि अवकाशः अस्ति चेत् सर्वेपि स्वस्व సహకారం కుర్వంతు। ఇప్పుడు అందరూ ఒక తెలుగులో కూడా చెప్తాను, అంటే మీకు అర్థమవుతుంది, అర్థమైంది, కానీ ఇంకొంచెం తెలియని వాళ్ళకి చెప్పడం కోసం మీరు చెప్తారు. ఎవరి ఉట్టిలు వాళ్ళు ఎంతమంది వచ్చారో అన్ని ఉట్లు తేవచ్చు. ఆ ఉట్లల్లో కొంచెం పెరుగు కానీ, పాలు కానీ, వెన్న కానీ, నెయ్యి కానీ, కృష్ణునికి ఏది ఇష్టమో అది, అటుకులు కానీ, పెరుగటుకులు కానీ, పాలటుకులు కానీ, ఇంకా వేరే అటుకులు కానీ, ఇవేవైనా ఉండవచ్చు. వాటినన్నింటినీ కూడా సిద్ధం చేసుకుంటాం. కనుక అవి మనమే చేసుకుంటే మంచిది. కార్యకర్తలు కూడా చేస్తారు, మనము కూడా ప్రయత్నం చేసి అందరము ఉట్లు, మన ఉట్లు వేరు, అది ఎక్కడైనా ముందుగానే ఇక్కడ మనం అన్నీ కూడా తీసుకుంటాం. మనమంతా గోప వేషము వేసుకొని రావాలి. అంటే అర్థం ఏమిటంటే తలకొక, మగవారికి అందరికి కూడా తలకొక గుడ్డ, ఆడవారంతా కూడా గొల్ల కొంగులు వేసుకొని, ఒక కడవ తెచ్చుకున్నా పర్వాలేదు, ఒక బిందె తెచ్చుకున్నా పర్వాలేదు. మీరు ఎక్కడి నుంచి వచ్చిన వాళ్ళు మాకు బిందెలే ఉంటాయని అంటే, ఇక్కడ కొనడానికి చాలా బిందెలు దొరుకుతాయి, మట్టి బిందెలు. ఈ మట్టి బిందెలు ఎన్నైనా దొరుకుతాయి ఇక్కడ, ఎందుకంటే కాశీ శ్మశానం కాబట్టి శ్మశానంలో ఇక్కడ సిద్ధంగా ఎన్నైనా కుండలు ఇస్తారు వాళ్ళు. ఆ కుండలు శ్మశానంలో ఉపయోగించేవి ఇప్పుడు ఉపయోగించవచ్చునా అనేది ఏం లేదు. కాశీలో అశౌచం లేదు కాబట్టి తొందరగా మనకు మన ఇంటికి ఒక కుండ, ఆ కుండకు ఒక రంగు వేసుకుందాం. అందులో పాలు కూడా ఇక్కడ బోల్డని దొరుకుతాయి. కాబట్టి ఎవరి పాలు, ఎవరి పెరుగు, ఎవరి కుండ, ఎవరి వస్తువులు వాళ్ళు తెచ్చుకోవడానికి ప్రయత్నం చేయవలసింది. కార్యకర్తలు కూడా కొన్ని వాళ్ళు ఏర్పాటు చేస్తారు. ఇంకా విశేషాలుగా ఉన్నట్టయితే మీరు వాటిని గురించి ఏర్పాటు చేయవచ్చు. అహం అత్ర సమాపయామి. నీరాజనాది విషయం మహోదయ వదిష్యతి. 10 క్షణాల్లో దీపాలు తీసుకొస్తాము. ఇక్కడ మన పూజా స్థలంలో ఉన్నటువంటి దీపాలు, ఒత్తులు, నూనె అన్నీ తీసుకొని వస్తాము. అందరూ దీపాలు వెలిగించుకొని అదే అందరు కలిసే వెళ్తాం. అందరూ అవన్నీ తీసుకొస్తాం. అసీఘాటే అసీఘాట్లో నుంచి దీపాలు వెలిగించుకొని అసీఘాట్కి వెళ్ళి అక్కడ హారతి ఇచ్చేసి వచ్చేద్దాము. ఇప్పుడు ప్రశాంతంగా వెళ్తాం. రేపు గోపవేషముతో వెళ్తాం. గోపవేషము చిన్నవాళ్ళు కానీ పెద్దవాళ్ళు కానీ ఏ వయస్సుల వాళ్ళైనా ధోవతి, ఉత్తరీయము, ప్రాచీన కాలపు చొక్కాలు ఏమైనా ఉంటే చొక్కాలు కూడా వేసుకోవచ్చు. నల్లటి రంగులవి ఏమైనా ఉన్నట్టయితే నల్లటి రంగుల వస్తువులు వేసుకోవచ్చు మగవాళ్ళు. అదే గొంగడ ఉంటుంది. తర్వాత తలపాగా కూడా ఒకటి ఉండాలి అందరికీ. ఇది గొల్ల వేషం. పూర్వకాలం గొల్లలు ఎలా ఉండారో అలా మనం అనుకొని, నేను గొల్లవాడిని అనుకోండి, అని పాతకాలపు గొల్లవాడిని అనుకొని మనమే వేసుకొని వద్దాం. ఎవరు చెప్పనక్కర్లేదు. అందరం వస్తాం. రేపు వారు తాతగారు కూడా మనతో పాటు గంగా నది దాకా వస్తారు అదే వాహనంలో. తప్పకుండా. ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహీం మహిషా. ఓ బ్రాహ్మణేభ్యః శుభమస్తు.
नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्य पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः। अधनाः सधनाः सन्तु जीवन्तु शरदां शतं। सर्वेत्र सुखिनः सन्तु सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। यन्मङ्गलं सहस्राक्षे सर्वलोकमयस्कृते वृत्रनाशे समभवत् तत्ते भवतु मङ्गलम्।